अभिवादये। अयमहमस्मि तेजप्रकाशः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रातः 11 वादने मन की बात इत्येतेन कार्यक्रममाध्यमेन देशवासिनां समक्षं निजविचारान् उपस्थापयेत्। आकाशवाण्या दूरदर्शनस्य च समस्तवाहिनीभिः नियतमस्ति तदीयप्रसारणम्। मासिकस्य प्रसिद्धस्य एतस्य रेडियो कार्यक्रमस्य एतत् 33अधिकैकशततमं संस्करणं भवेत्। पश्चिमबङ्गालराज्ये द्वितीयचरणाय निर्वाचनप्रचाराभियानमस्ति चरमस्तरे। प्रधानमन्त्री मोदिनः अद्य 24 परगना हुगली इति स्थाने नियता जनसभा। कोलकातानगरे कुर्यादसौ मार्गीयं प्रदर्शनं। प्रचाराभियाने विपक्षिदलानि अपि सन्ति सर्वशक्त्या संरतानि। गुजरात राज्ये अद्य निकाय निर्वाचनेभ्यः मतदानं नियतम्। 4 कोटितः अधिकाः मतदाताः 9 सहस्राधिकप्रत्याशिनां नियतेः करिष्यन्ति निर्णयम्। अनेकेषु आसनेषु निर्विरोधः कमलोत्पत्तिः दृश्यते। संयुक्त राज्य अमेरिका ईरान शान्तिवार्ता पुनः स्थिता अनिर्णीता। वार्तां विना एव प्रत्यावर्तितः ईरान देशस्य विदेशमन्त्री अब्बास अराघची इत्यसौ तावत् ट्रम्प इत्यसौ वक्तव्ये सस्पष्टमकथयत् यत् अधुना दूरभाषे एव स्यात् कापि वार्ता। अन्ते कनिष्ठवर्गीय लक्ष्यवेध विश्वचषक प्रतियोगितायां भारतस्य भद्रतरं प्रदर्शनं प्रवर्तमानम्। वंशिका चौधरी चिराग शर्मा इति एताभ्यां लक्षितं स्वर्णपदके लक्ष्यं। भारतं भजते तालिकायां शीर्षस्तरम्। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी श्रीराम कॉलेज ऑफ कॉमर्स इत्येतस्य महाविद्यालयस्य प्रबन्धननिकायसम्बद्धं प्रतिनिधिमण्डलम् अमिलत्। प्रधानमन्त्री एतस्य चित्राणि स्वस्य सामाजिकसञ्चारपटले स्थापयन् स्वस्मिन् सन्देशे लिखितवान् यत् श्रीराम कॉलेज ऑफ कॉमर्स इत्येषः महाविद्यालयः भारतस्य प्रतिष्ठितेषु शिक्षणसंस्थानेषु अन्यतमः अस्ति। तेन प्रकाशितं यत् अस्मिन् वर्षे अस्य महाविद्यालयस्य शताब्दसमारोहः आचर्यते। तेन एतन्निमित्तम् एका स्मारकत्वेन पत्रवाहमुद्रितचिटिका अपि प्रवर्तिता। अस्य महाविद्यालयस्य यात्रायै उपलब्धये तावत् प्रधानमन्त्रिणा च हार्दिकशुभाशयाः अपि प्रख्यापिताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रातः 11 वादने मन की बात इत्येतेन कार्यक्रममाध्यमेन देशवासिनां समक्षं निजविचारान् उपस्थापयेत्। मासिकस्य प्रसिद्धस्य एतस्य रेडियो कार्यक्रमस्य एतत् 33अधिकैकशततमं संस्करणं भवेत्। मन की बात इत्याख्यः एषः कार्यक्रमः आकाशवाण्याः अथ दूरदर्शनस्य च सर्वाभ्यः वाहिनीभ्यः प्रसारितः भवेत्। एतस्य च सजीवं प्रसारणम् आकाशवाण्याः दूरदर्शनस्य च सर्ववाहिनीभ्यः प्रधानमन्त्री कार्यालयस्य अथ सूचना प्रसारण मन्त्रालयस्य यूट्यूब वाहिनीभ्यः अपि प्रसारितं स्यात्। पश्चिमबङ्गालराज्ये निर्वाचनप्रचाराभियानं चरमस्तरे अस्ति। एतस्मिन् क्रमे प्रधानमन्त्री नरेन्द्र मोदी अद्य बङ्गालाभियानाय जनसभाद्वयम् एकं च मार्गीयप्रदर्शनं कुर्यात्। तत्र प्रधानमन्त्री मोदी बनगांव आरामबाग इति स्थानद्वये जनसभां सम्बोधयेत्। ततः सायंकाले राजधान्यां कोलकातानगरे प्रधानमन्त्री भव्यं मार्गीयं प्रदर्शनं विधाय स्वं शक्तिप्रदर्शनं कुर्यात्। पश्चिम बंगाल विधानसभा निर्वाचनक्रमे द्वितीयस्य अन्तिमस्य च चरणस्य मतदानात् पूर्वं निर्वाचनायोगेन कठोराचरणं प्रदर्शितं। शान्तिपूर्णरीत्या निर्वाचनं कारयितुम् आयोगेन 11 संख्याकानां नूतनानाम् आरक्षिपर्यवेक्षकाणां नियुक्तिः कृता अस्ति। अनेन सहैव राज्ये एतावता आहत्य 51 संख्याकाः आरक्षिपर्यवेक्षकाः नियुक्ताः जाताः। तत्रैव आरामबाग, बनगांव, बैरकपुर, संदेशखाली इत्येतेषु स्थानेषु
मतदातृसंरचनायाः अपि निरीक्षणं कृतं गतम्। एतस्मिन् अवधौ मुख्यः कार्यपालकाधिकारी मनोज कुमारः अग्रवालः, विशेष पर्यवेक्षकः सुब्रत गुप्तः, विशेषारक्षि पर्यवेक्षकः NK मिश्रः च उपस्थिताः आसन्। द्वितीयचरणे मतदानक्रमे सुरक्षां प्राशासनिक व्यवस्थां च दृढां कर्तुम् एते पदक्षेपाः स्वीकृताः सन्ति, येन एप्रिल् मासस्य 29 दिने आयोक्ष्यमाणं निर्वाचनं शान्तिपूर्णरीत्या सम्पन्नं भवेदिति। उपराष्ट्रपतिः CP राधाकृष्णन् वर्यः जयपुरम् अगच्छत्। तत्र असौ राजस्थान विश्वविद्यालयस्य 35तमे दीक्षान्त समारोहे मुख्यातिथित्वेन उपस्थितः अभवत्। एतस्मिन् अवसरे राज्यपालः, उपमुख्यमन्त्री, कुलपतिः, अन्य च गणमान्याः उपस्थिताः अभवन्। उपराष्ट्रपतिना विद्यार्थिभ्यः अभिनन्दनं प्रख्यापितं। तत्र तेन उक्तं यत् अत्र समर्जितं ज्ञानं भवतां भावि प्रगतेः आधारः भविष्यति। एतत्क्रमे असौ आत्मनिर्भर भारतस्य, विकसित भारतस्य च स्वप्नं साकारयितुं युवकानां भूमिकां विशिष्य प्रतिपादितवान्। The knowledge you have gained here is a tool for your progress in the future. With the vision of our Honorable Prime Minister Shriman Narendra Modi ji of an Atmanirbhar Bharat and the big target, an aspiration goal of a Viksit Bharat, your role becomes even more significant. You should become the job creators rather than job seekers. And you should become innovators, and you are the nation builders of the future. तत्र उपराष्ट्रपतिः जयपुरे स्थिते भगवान् महावीर कर्करोग चिकित्सालयेन अनुसंधान केन्द्रेण च आयोजिते 23तमे कर्करोगोत्तर जीवी दिवसाचरणे कार्यक्रमे अपि सहभागितां विहितवान्। एतस्मिन् प्रसंगे तेन कर्करोगेभ्यः जनानां रक्षणाय कार्यरतानां संस्थानां प्रशंसा विहिता। तेन उक्तं यत् उपराष्ट्रपतिभवनं विविधाभिः संस्थाभिः सह समन्वयं करोति, येन कर्करोगचिकित्सायै विश्वे विधीयमान प्रगतिः अत्र अपि स्वीकर्तुं प्रभवेत्। गुजरात राज्ये अद्य निकाय निर्वाचनेभ्यः मतदानं नियतमस्ति। 4 कोटितः अधिकाः मतदातारः 9,000 प्रत्याशिनां नियतेः निर्णयम् अद्य कुर्युः। तत्र अनेकेषु आसनेषु निर्विरोधः भाजपा इति दलस्य विजयः जातः एव इति अवधातव्यः विषयः। भारतस्य महापञ्जीयक जनगणनायुक्त कार्यालयस्य अनुसारं जनगणना 2027 इति एतदर्थं देशव्यापिनी शुल्कमुक्त सेवा संख्या 1855 सक्रिया अभवत्। अनया सहाय्यसेवया गृहसूचीकरणेन आवासजनगणनया च सम्बद्धं मार्गदर्शनं प्राप्तुं शक्येत। एषा मार्गदर्शनसूचना क्षेत्रीयभाषासु आङ्ग्लभाषायां च उपलब्धा स्यात् इति। भाजपा इत्येतस्य दलस्य नेता अथ दिल्ली प्रशासनस्य राज्यमन्त्री प्रवेश साहिब सिंह देहल्याम् आयोजितायाम् एकस्यां पत्रकारवार्तायाम् आम आदमी पार्टी इत्येतस्य दलस्य नेतारम् अरविंद केजरीवालं भृशं निन्दितवान्। असौ विज्ञापितवान् यत् केजरीवालः दिल्लीवासिभिः सह वञ्चनाम् अकरोत्। भ्रष्टाचारबलेन केजरीवालः विविधकार्याणि साधितवान् इति एतादृशान् आरोपान् असौ ख्यापितवान्। 5 बेडरूम है, 4 ड्राइंग रूम है, लॉबी है, जो शीश महल में हमको गोल्डन टॉयलेट सीट जो हमको नहीं मिली थी, शायद वो इसी घर में आई है। जितना दिमाग उन्होंने पूरे एक एक कमरे में कारपेट कौन सा होना चाहिए, पत्थर कौन सा होना चाहिए, लाइट कौन सी होनी चाहिए, पेंटिंग कौन सी लगनी चाहिए, कलर क्या होना चाहिए, ये सब में लगाया होगा। अगर इतना दिमाग वो अगर दिल्ली की जनता में लगा देते, दिल्ली के कामों में लगा देते, इतना समय भी लगा देते, तो शायद आज उनके कार्यकर्ता उनकी पार्टी को नहीं छोड़ के जा रहे होते। दिल्ली में भारतीय जनता पार्टी की सरकार जो काम कर रही है, इतनी मेहनत कर रही है, शायद उनको इसलिए करना पड़ रहा है क्योंकि 11 साल में उन्होंने कोई भी विकास का कार्य नहीं किया।
ऋतुविज्ञानविभागेन देशस्य अनेकेषु विभागेषु वर्धमानं तापमानम् उद्दिश्य उष्णवातिसम्बद्धाः दिङ्निर्देशाः प्रकाशिताः सन्ति। विभागस्य आकलनानुसारम् उत्तरपश्चिमवर्तिनि अथ मध्यभारतस्य अनेकेषु भागेषु अधिकतमं तापमानम् अधुना 40 डिग्री सेल्सियस् इत्यतः 44 डिग्री सेल्सियस् मितम् अस्ति। राजस्थानस्य श्रीगङ्गानगरे उच्चतमं तापमानं 44.5 डिग्री सेल्सियस् मितम् अस्ति। तत्रैव अनेकेषु क्षेत्रेषु तापमानं सामान्यतः 5 डिग्री सेल्सियस् इत्यतः अधिकम् उत ततः अपि अधिकं दृष्टिगतम्। विभागेन सङ्केतितमस्ति यत् आगामिषु दिनेषु जम्मूकश्मीर, हिमाचलप्रदेश, पंजाब, हरियाणा, देहली, उत्तरप्रदेश, राजस्थान इत्येतैः राज्यैः सह मध्यभारतस्य कतिपयक्षेत्रेषु ग्रीष्मकालिक उष्णवायोः तस्य प्रकोपस्य प्रबला सम्भावना अस्ति। पश्चिम एशिया क्षेत्रे कूटनीतिकप्रयासेषु राष्ट्रपतिना ट्रम्प इत्यमुना ईरानदेशेन सह शान्तिवार्तायै संयुक्तराज्य अमेरिका देशीय वार्ताकाराणां प्रस्ताविता पाकिस्तानदेशयात्रा अकस्मात् निरस्ता। तेन स्ववक्तव्ये सस्पष्टमुदीरितं यत् संयुक्तराज्य अमेरिकादेशः अधुना वार्तायै स्वं कञ्चित् प्रतिनिधिमण्डलं पाकिस्तानं न प्रेषयिष्यति इति। राष्ट्रपतिना उक्तं यत् तेषां प्रतिनिधयः 18 होरावधिकां यात्रां प्रकृत्य तत्र न गमिष्यन्ति। अस्मत् सकाशं सर्वेपि विकल्पाः सन्ति। यदि ते संवादं समीहन्ते तर्हि अस्मान् कदापि दूरभाषं कर्तुं प्रभवन्ति। तस्य एतेन वक्तव्येन सस्पष्टम् अस्ति यत् संयुक्तराज्यामेरिकादेशः प्रकृतस्थितौ ईरानदेशेन सह वार्तामादाय दृढतया स्थितः अस्ति। एतस्य निर्णयस्य पश्चात् क्षेत्रीयसङ्घर्षः इतोपि वर्धेत इति आशङ्क्यते। ISSF इत्येतस्यां कनिष्ठवर्गीयायां लक्ष्यवेधविश्वचषकप्रतियोगितायां भारतीयवृन्दस्य भद्रतरं प्रदर्शनं प्रवर्तमानमस्ति। वंशिका चौधरी, चिराग शर्मा इत्येताभ्यां स्वर्णपदकस्य अवाप्तये सत्सङ्कल्पः कृतः अस्ति इति। एतावता तु भारतं तालिकायां शीर्षस्तरे स्थानं भजते। एतद् वार्ता संस्करणम् इदानीं सम्पद्यते। अभिनववार्ताभिः सह वयं पुनरुपस्थास्यामः। तावत् मङ्गलं भूयात्।